अथ 45 सर्गः। सर्वांश्चाहूय सुग्रीवः प्लवगान् प्लवगर्षभः समस्तांश्चाब्रवीद्राजा रामकार्यार्थसिद्धये। एवमेतद्विचेतव्यम् भवद्भिर्वानरोत्तमैः तदुग्रशासनम् भर्तुर्विज्ञाय हरिपुङ्गवाः शलभा इव सञ्छाद्य मेदिनीम् सम्प्रतस्थिरे। रामः प्रस्रवणे तस्मिन्यवसत्सः लक्ष्मणः प्रतीक्षमाणस्तम् मासम् सीताधिगमने कृतः। उत्तरान्तु दिशम् रम्याम् गिरिराजसमावृताम् प्रतस्थे सहसा वीरो हरिः शतबलिस्तदा। पूर्वाम् दिशम् प्रति ययौ विनतो हरियूथपः ताराङ्गदादिसहितः प्लवगः पवनात्मजः। अगस्त्याचरितामाशाम् दक्षिणाम् हरियूथपः पश्चिमाम् च दिशम् घोराम् सुषेणः प्लवगेश्वरः। प्रतस्थे हरिशार्दूलो दिशम् वरुणपालिताम् ततः सर्वादिशो राजा चोदयित्वा यथा तथम् कपिसेनापतिर्वीरो मुमोदसुखितः सुखम्। एवम् सञ्चोदिताः सर्वे राज्ञा वानरयूथपाः स्वाम् स्वाम् दिशमभिप्रेत्य त्वरिताः सम्प्रतस्थिरे। नदन्तश्चोन्नदन्तश्च गर्जन्तश्च प्लवङ्गमाः क्ष्वेडन्तो धावमानाश्च विनदन्तो महाबलाः। एवम् सञ्चोदिताः सर्वे राज्ञा वानरयूथपाः आनयिष्यामहे सीताम् हनिष्यामश्च रावणम्। अहमेको वधिष्यामि प्राप्तम् रावणमाहवे। ततश्चोन्मथ्य सहसा हरिष्ये जनकात्मजा वेपमानाम् श्रमेणाद्य भवद्भिः स्थीयतामिति। एक एवाहरिष्यामि पातालादपि जानकीम् विधमिष्याम्यहम् वृक्षान् दारयिष्याम्यहम् गिरीन् धरणीम् दारयिष्यामि क्षोभयिष्यामि सागरान्। अहम् योजनसङ्ख्यायाः प्लवेयम् नात्र संशयः शतयोजनसङ्ख्यायाः शतम् समधिकम् ह्यहम्। भूतले सागरे वापि शैलेषु च वनेषु च पातालस्यापि वा मध्ये न ममाच्छिद्यते गतिः। इत्येकैकस्तदा तत्र वानराबलदर्पिताः ऊचुश्च वचनम् तस्य हरिराजस्य सन्निधौ। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 45 सर्गः।